ओम श्री गणेशाय नमः। ओम श्री हनुमते नमः। अथ श्री सुंदरकांडः सप्तविंशः सर्गः। इत्युक्ताः सीतया घोरं राक्षस्यः क्रोधमूर्छिताः काश्चिज्जग्मुस्तदाख्यातुं रावणस्य दुरात्मनः। ततः सीतामुपागम्य राक्षस्यो घोरदर्शिनाः पुनः पुरुषमेकार्थमनार्थमथाब्रुवन् अद्येतानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतद्यथा सुखम्। सीतां ताभिर्नार्याभिर्दृष्ट्वा सन्तर्जितां तदा राक्षसी त्रिजटा वृद्धा शयाना वाक्यमब्रवीत् आत्मानं खादता नार्या न सीतां भक्षयिष्यथ जनकस्य सुतामिष्टां स्नुषां दशरथस्य च। स्वप्नो यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानां भावाय भर्तुरस्य भवाय च। एवमुक्ता श्रीजटया राक्षस्यः क्रोधमूर्छिताः सर्वा एव ब्रुवन् भीतास्त्रिजटां तामिदं वचः। कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि। तासां श्रुत्वा तु वचनं राक्षसीनां मुखाच्युतम् उवाच वचनं काले त्रिजटा स्वप्न संशितम् गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां युक्तां हंससहस्रेण स्वयमास्थाय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः। स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं श्वेतं पर्वतमास्थिता रामेण संगता सीता भास्करेण प्रभायथा। राघवश्च मया दृष्टश्चतुर्दंष्ट्रं महागजम् ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ। ततस्तस्य नगस्याग्रे या काष्ठसदन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता भर्तुरङ्कात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिना परिमार्जति। ततस्ताभ्यां कुमाराभ्यामास्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरिस्थितः पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयं इहोपयातः काकुत्स्थः सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः। एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः। न हि रामो महातेजः शोक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गः पापजनैरिव। रावणश्च मया दृष्टः क्षितौ तैलसमुक्षितः रक्तवासः पिबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादद्य रावणः पतितो भुवि हृष्यमाणस्त्रिया दृष्टो मुण्डः कृष्णाम्बरः पुनः
रथेन खरयुक्तेन रक्तमाल्यानुलेपनः पिबंस्तैलं हसन्नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रं दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्चिराभूमौ गर्दभाब्दय मोहित सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिग्वासा दुर्वाक्यं प्रलपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमं मलपङ्कं प्रविश्याशु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदारक्तवासिनी कालिकर्दमलिप्ताङ्गी दिशं यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे दृष्टास्तैलसमुक्षिताः वराहेण दशग्रीवः शिंशुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयाता दक्षिणां दिशम् एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्ख दुन्दुभिर्निर्घोषैर्नृत्यगीतैरलङ्कृतः आरुह्य शैलसङ्काशं मेघस्तनितनिस्वनं चतुर्धन्तं गजं दिव्यमास्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धं वहाय समुपस्थितः समाजश्च मया दृष्टो गीतवादित्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससाम् लंका चेयं पुरी रम्या सवाजिरथ कुंजरा सागरे पतिता दृष्टा भग्न गोपुर तोरणा लंका दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना सीत्वा तैलं प्रनित्ताश्च प्रहसन्त्यो महास्वनः लंकायां भस्म रूक्षायां सर्वा राक्षसयोषितः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवा रक्तं निवसनं गृह्य प्रविष्टा गोमय हृदे अपगच्छत नश्यध्वं सीतामाप्नोति राघवः घातयेत् परमामर्षि युष्मान् सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासमनुव्रतां भर्त्सितां तर्जितां वापि नानुमंस्यति राघवः तदलं क्रूरवाक्यैश्च सान्त्वमेवाभिधीयताम् अभियाचां वैदेहीमेतद्धि मम रोचते यस्यामेवं विधः स्वप्नो दुःखितायां प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याच्यध्वं राक्षस्य किं विवक्षया राघवाद्धिभयं घोरं राक्षसानामुपस्थितम् प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा अल्मेषा परित्रारुं राक्षस्यो महातो भयात् अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्ष्ये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् अदुःखार्हमिमां देवीं वैहाय समुपस्थिताम् अर्थसिद्धिं तु वैदेह्यः पश्याम्यहमपुस्थिताम् राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु
श्रोतुमस्य महत्प्रियम् दृश्यते च स्फुर्चक्षुः पद्मपत्रमिवायतम् ईषच्च ऋषितो वास्य दक्षिणाय दक्षिणः अकस्मादेव वैदेय बहुरेकः प्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरतस्थितम् पक्षी च शाखानिलयं प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतं वाचमुदीरयानः पुनः पुनश्चोदयति वरिष्ठः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे सप्तविंशः सर्गः। अष्टाविंशः सर्गः। साराच्छसेन्द्रस्य वचो निशम्य तद्रावणस्य प्रियं प्रियार्ता सीता वितत्रासे यथा वनान्ते सिंहाभिपन्ना गजराजकन्या साराक्षसी मध्यगता च भीरु वाग्भीवृशं रावणतर्जिता च कान्तारमध्ये विजने विसृष्टा बालेव कन्या विललाप सीता सत्यं वदेतं प्रवदन्ति लोके नाकाल मृत्युर्भवतीति सन्तः यत्राहमेवं परिभर्स्यमाना जीवामि दीना क्षणमप्यपुण्या सुखाद्विहीनं बहुदुःखपूर्णं मिदं तु नूनं हृदयं स्थिरं मे विस्यर्ते यन्न सहस्रदाद्य वज्राहतं शृङ्गमिवाचलस्य वैवास्ति दोषो मम नूनमत्र वध्याहमस्या प्रियदर्शनस्य भावं न चास्याहमनुप्रदातु मलं द्विजो मन्त्रमिवा द्विजाय नूनं ममाङ्गानि चिरादनार्यः शस्त्रैषिते छेष्यति राक्षसेन्द्रः तस्मिन् ननागच्छति लोकनाथे गर्भस्थजन्तोरिव शल्यकृन्तः दुःखं वदेतं मम दुःखिताय मासोचिरायाधिगमिष्यतो द्वौ बद्धस्य वध्यस्य तथा निशान्ते राजापराधाधिवतस्करस्य हा राम हा लक्ष्मण हा सुमित्रे हा राम मातः सह मे जनन्या ईशा विपदाम्यहमल्पभाग्या महारवेणोरिव मूढवाता तरस्विनो धार्यता मृगस्य सत्त्वेन रूपं मनुजेन्द्रपुत्र नूनं विशस्तो मम कारणात्तो सिंहर्षभोद्वा विवैद्युतेन नूनं सकालो मृगरूपधारी मामल्पभाग्यां लुलुभे तदानीं यत्यार्यपुत्रं विससर्ज मूढा रामानुजं लक्ष्मणपूर्वजं च हा राम सत्यव्रत दीर्घबाहो हा पूर्णचन्द्र प्रतिमान वक्त्र हा जीवलोकस्य हितः प्रियश्च वध्यां न मां वेत्सि राक्षसानाम् अनन्यदैवत्वमियं क्षमा च भूमो च सय्यानियमश्च धर्मे पतिव्रतान्त्वं विफलं ममेदं कृतकृष्ण कृष्णेव मानुसारम्
मोघो हि धर्मश्चरितो मयायं तथैकपत्नीत्वमिदं निरर्थम् या त्वां न पश्यामि कृशा विवर्णा हीना त्वया सङ्गमने निरासा पितुर्निर्देशं नियमेन कृत्वा वनानिवृत्तश्चरितव्रतश्च स्त्रीभिः अस्तु मन्ये विपुलेक्षणाभिस्त्वं रंस्यते वीतभयः कृतार्थः अहं तु राम त्वयि जातकामा चिरं विनाशाय निबद्धभावा मोघं चरित्वाथ तपोवृतं च त्यक्ष्यामि दिग्जीवतमल्पभाग्यां साजीवितं क्षिप्रमहं त्यजेयं विषेण शस्त्रेण शितेन वापि विषस्य दाता नैमेऽस्ति कश्चित् शस्त्रस्य वाक्मेस्मनि राक्षसस्य इतीव देवी बहुधा विलप्य सर्वात्मनारामनुस्मरन्ति प्रवेपमाना परिशुष्कवक्त्रा नगोत्तमं पुष्पितमाससाद सा शोकतप्ता बहुधा विचिन्त्य सीता विगृथनं गृहीत्वा उद्बुद्ध्य वेणुगृथिनीन् शीघ्र महं गमिष्यामि यमस्य मूलम् उपस्थिता सा मृदु सर्वगात्री शाखां गृहीत्वा त्वनगस्य तस्यास्तु रामं प्रविचिन्तयन्त्या रामानुजं स्वं चलकुलं शुभाङ्ग्याः शोकानिमित्तानि तथा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूव पुरापि सिन्ध्यानुपल्छितानि इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टाविंशः सर्गः। अथ श्री सुन्दरकाण्डः एकोनत्रिंश सर्गः। तथागतां तां व्यथिताम् अनिन्दितां व्यपेतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रिया जुष्टम् इव उपजीविनः तस्याशुभं वामम् अरालपक्ष्म राजीवृतं कृष्णविशालशुक्लम् प्रास्पन्दत एकं नयनं सुकेश्या मीन आहतं पद्मम् इव अभिताम्रम् भुजश्च चार्वञ्चितपीनवृत्तः पर अर्ध्यकाले अगुरुचन्दन अर्हः अनुत्तमेन अध्युषितः प्रियेण चिरेण वामः समवेपत आशु गजेन्द्रहस्तप्रतिमश्च पीनः तयोः द्वयोः संहतयोः सुजातः प्रस्पन्दमानः पुनः उरु अस्या रामं पुरस्तात् स्थितम् आचचक्षे शुभं पुनर्हेम समानवर्णम् इषत्रजोध्वस्तम् इव अमल अक्षः वासस्थिताया शिखरग्रदन्त्यः किञ्चित् परिस्रंसत चारुगात्र्यः एतैर्निमित्तैः अपरैः च सुभ्रुः सम्बोधिता प्राग् अपि साधु सिद्धैः वात आतप क्लान्तम् इव प्रनष्टम् वर्षेण बीजं प्रतिसंजहर्ष तस्याः पुनः बिम्बफल उपमोष्ठम् स्वक्षीभृकेश अन्तम् अरालपक्ष्म वक्त्रं बभासे सितशुक्लदंष्ट्रम् राहोर्मुखात् चन्द्र इव प्रमुक्तः
सावीत शोकाव्यपनीत तंद्री शांत ज्वरा हर्ष विबुद्ध सत्वा अशोभत आर्या वदनेन शुक्ले शीत अंशुना रात्रिः इव उदितेन। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 29 सर्गः। त्रिंशः सर्गः। हनुमान् अपि विक्रान्तः सर्वं शुश्राव तत्त्वतः। सीतायाः त्रिजटायाः च राक्षसीनां च तर्जनम् अवेक्षमाणः तां देवीं देवताम् इव नन्दने। ततो बहुविधां चिन्तां चिन्तयामास वानरः। यां कपीनां सहस्राणि सुबहुनि अयुतानि च दिक्षु सर्वासु मार्गन्ते सा इयम् आसादिता मया। चारेण तु सुयुक्तेन शत्रुः शक्तिम् अवेक्षिता गूढेन चरिता तावत् अवेक्षितम् इदं मया। राक्षसानां विशेषः च पुरी च इयम् अवेक्षिता राक्षस अधिपते अस्य प्रभावो रावणस्य च। युक्तं तस्य प्रमेयस्य सर्वसत्त्वोदयावतः समासासयुतं भार्यां पतिदर्शन काञ्चीम् अहम् आश्वासयामि येनाम पूर्णचन्द्रनिभ आननाम् अदृष्ट दुःखां दुःखस्य न हि अन्तम् अधिगच्छति। यदि हि अहम् इमां देवीं शोक उपहत चेतनाम् अनाशास्य गमिष्यामि दोषवत् गमनं भवेत्। गते हि मयि तत्र इयं राजपुत्री यशस्विनी परित्राणम् अविदन्ति जानकी जीवितं त्यजेत। मया च स महाबाहु पूर्णचन्द्रनिभाननः समासास्वैतं न्यायः सीता दर्शन लालसः। निशाचरीणां प्रत्यक्षम् अक्षमं च अभिभाषणम् कथं नु खलु कर्तव्यम् इदं प्रक्षुगतो हि अहम्। अनेन रात्रिशेषेण यदि न आश्वास्यते मया सर्वथा न अस्ति सन्देहः परित्यक्ष्य जीवितम्। रामः च यदि प्रक्षेण माम किं माम सीता अब्रवीत वचः किम अहं तं प्रति ब्रूयाम् असंभाष्य सुमध्यमाम्। सीता सन्देश रहितं माम इतः त्वरया गतम्। निर्दहेत अपि काकुत्स्थतः क्रुद्धः त्रिवेण चक्षुषा। यदि चेत् योजस्यामि भर्तारं राम कारणात् व्यर्थम् आगमनं तस्य ससैन्यस्य भविष्यति। अन्तरं तु अहम् आसाद्य राक्षसीनाम् इह स्थितः शनैः आश्वास्यस्यामि संताप बहुलामिमाम्। अहं हि अतितनुः चैव वनरः च विशेषतः वाचं च उदाहरिष्यामि मानुषीम् इह संस्कृताम्। यदि वाचं प्रदर्श्यामि द्विजाति इव संस्कृताम् रावणं मन्यमाना माम सीता भीता भविष्यति। वानरस्य विशेषेण कथं स्यात् विभाषणम् अवश्यम् एव वक्तव्यम् मानुषं वाक्यम् अर्थवत्। मया सान्त्वितं शक्या न अन्यथा इयमनन्दिता। सा इयम् आलोक्य मे रूपं जानकी भासितं तथा रक्षोभिः त्रासिता पूर्वं भूय त्रासं गमिष्यति। ततो जात परित्रासा शब्दं कुर्यान् मनस्विनी
जानमाना विशालक्षी रावणं कामरूपिणम् सीतया च कृते शब्दे सहसा राक्षसी गणः नानाप्रहरणो घोरः समेयात् अन्तकुपमः ततो मां सम्परिक्षिप्य सर्वतो विकृत आननाः वधे च ग्रहणे चैव कुर्य यत्नं तथा यथा बलं गृहाशाखा प्रशाखाश्च स्कन्धश्चोत्तम साखिनां दृष्टा विपरीधावन्तं भवेयुर्भय शङ्किताः मम रूपं च सम्प्रेक्ष्य वनं विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुः विकृत आननाः ततः कुर्यः समाहानं राक्षस्यो रक्षसाम् अपि राक्षस इन्द्र नियुक्तानां राक्षस इन्द्र निवेशने ते शूलसरनिस्पृशं विविध आयुध पाणयः आपतेयु विमर्दे अस्मिन् वेगेन उदिग्र कारिणः संक्रुद्धः तैव तु परितो विद्मन् रक्षसां बलम् शक्नुयुं न तु सम्प्राप्तुं परं पारं महाउदधे मां वाग्युवः आप्लुप्य बहवः शीघ्रकारिणः स्यात् इयं च अग्रहीत अर्था मम च ग्रहणं भवेत् हिंसा अभिरुचियो हिंस्यो इमाम वा जनक आत्मजात जाम विपन्नं स्यात् ततः कार्यं राम सुग्रीवयोः इदम् उद्देशे नष्टमार्गे अस्मिन् राक्षसे परिवारिते सागरे परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिः मयि संयुगे न अन्यं पश्यामि रामस्य सहायं कार्यसाधने विमृशं च न पश्यामि यो हते मयि वानरः शतयोजन्वितीक्ष्णं लङ्घयेत् महाउदधिं कामं हन्तुं समर्थोऽस्मि सहस्राणि अपि रक्षसां न तु शक्ष्यामि सम्प्राप्तुं परं पारं महाउदधेः असत्यानि च युद्धानि संशयो मे न रोचते कः च निःसंशयं कार्यं कुर्यात् प्राज्ञः ससंशयम् एष दोषो महान् ईशान मम सीता अभिभाषणे प्राणत्यागः च वैदेहा भवेत् अनभिभाषणे भूताः च अर्था विनश्यन्ति देशकाल विरोधिताः विक्लवं दूतम् आसाद्य तमः सूर्य उदये यथा अर्थ अनर्थ अंतरे बुद्धि निश्चिता अपि न शोभते घातयन्ति हि कार्याणि दूता पंडित मानिनः न विनश्येत कथं कार्यं वैक्लव्यं न कथं भवेत् लग्नं च समुद्रस्य कथं नु न वृथा भवेत् कथं नु खलु वाक्यं मे शृणुयान् न उद्विजेत च इति संचित्य हनुमान चकार मतिमान मतिम् रामम् अक्लिष्ट कर्माणं स्वबन्धुम् अनुकीर्तयन् नयेनामुत्तेजयिष्यामि तत् बन्धु गतमानसाम् इक्ष्वाकूणां वरिष्ठस्य रामस्य विदित आत्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्राविष्यामि सर्वाणि मधुरां प्रभुवन् गिरम् श्रद्धास्यति यथा हि इयं तथा सर्वं समाददे इति स बहुविधाम् अनुभावो जगति पते प्रमदाम् अवेक्षमाणः मधुरम् अवितथं जगात वाक्यं द्रुमविटप अंतरम् आस्थितो इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 30 सर्गः। अथ श्री सुन्दरकाण्डः 31 सर्गः। एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संशवे मधुरं वाक्यं वैदेह्या व्याजहारः राजा दशरथो नाम रथकुञ्जरवाजिनां पुण्यशीलो महाकीर्तिः
ऋजु आसीन् महायशः राजर्षीणां गुणश्रेष्ठस्तपसा चर्षिभिः समः चक्रवर्ती कुले जातः पुरंदर समो बले अहिंसा रतिः अक्षुद्रो गृणी सत्य पराक्रमः मुख्यश्च इक्ष्वाकु वंशस्य लक्ष्मीवर्धनः पार्थिव व्यञ्जनैर्नरः युक्तः पृथुश्री पार्थिव ऋषभः पृथिव्यां चतुरन्तयां विश्रुतः सुखदः सुखी तस्य पुत्रः प्रियो ज्येष्ठतारा अधिपनिभ आननः रामो नाम विशेषज्ञ श्रेष्ठ सर्वधनुष्मतां रक्षिता स्वस्य वृतस्य स्वजनस्य अपि रक्षिता जीवलोकस्य धर्मस्य च परं तपः तस्य सत्य अभिसन्धस्य वृद्धस्य वचनात् पितुः स भार्यः स च भ्रात्रा वीरः प्रव्रजितो वनम् तेन तत्र महाअरण्ये मृगयां परिधावता राक्षसा निहता शूरा कामरूपिणः जनस्थानवधं श्रुत्वा हतौ च खरदूषणौ ततः तु अमर्ष अपहृता जानकी रावणेन तु वञ्चयित्वा वने रामं मृगरूपेण मायया स मार्गमाणस्तां देवी रामसीतामनिन्दिताम् आससाद वने मित्रं सुग्रीवं नाम ततः स वालिनं हत्वा परं पुरं जयः प्रायच्छत् कपिराजम्य तत्सुग्रीवाय महाबलः सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः अहं सम्पाति वचनाच्छतयो जनमायतम् अस्या हेतोर्विशालाक्ष्यः सागरं वेगवान् प्लुतः यथा रूपां यथा वर्णां यथा लक्ष्मीं वै निश्चिताम् अश्रौषं राघवस्य अहं सा इयम् आसादिता मया विरराम एवं उक्त्वा असौ वाचं पानरः पुंगवः जानकी च अपि तच्छ्रुत्वा विस्मयं परमं गता ततः सा वक्र केश अन्ता सुकेशी केश संवृतम् उन्नम्य वदनं भीरुः शिंशपा वृक्षम् ऐक्षत निशम्य सीता वचनं कपेश्च दिशश्च सर्वाः प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ती सातीर्यगूर्ध्वं च तथा अपि यदस्तान् निरीक्ष्यमाणा तम् अचिन्त्य बुद्धिम् ददर्श पिंग अधिपते अमात्यं वात आत्मजं सूर्यम् इव उदस्थम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुंदरकांडे 31 सर्गः। ओम श्री सीतारामचंद्राभ्यां नमः।